गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। हाँ, इदानीं ब्रह्मज्ञानविषये एव इतोपि चलति। यः ब्राह्मणशब्दस्य अर्थनिर्णयः कृतः खलु ब्रह्मज्ञानी इति। आ, तदेव इदानीं विप्रशब्देनापि उक्त्वा तदीय ब्रह्मज्ञानी लक्षणानि कानिचन इदानीं कथ्यन्ते। विप्राणां विनयो ह्येष शमः प्राकृत उच्यते दमः प्रकृतिदान्तत्वात् एवं विद्वान् शमं व्रजेत्। इदानीं किमुच्यते इत्युक्तौ आ, यथा कर्मिणः विद्यादिकं वर्तते, नाम इदं कर्तव्यं मोक्षार्थत्वेन इदं कर्तव्यम् इति, तथा ज्ञानिनः विधिः कोऽपि न भवति। कुतः? सर्वं स्वभावजं वर्तते अस्य। नाम अनेन किं कर्तव्यं? शमः कर्तव्यः, नाम इन्द्रियनिग्रहादिकं सम्पादनीयं, नाम तेन इन्द्रियविक्षेप वारणं इदानीम् इन्द्रियनिग्रहो नाम कः? इन्द्रियाणाम् इन्द्रियैः तत्तद्वृत्ति निराकरणं खलु। नाम इन्द्रियाणां बहिर्गमनं यथा न स्यात् तथा कर्तव्यम्। इदं तु स्वाभाविकं, नूतनं किमपि नास्ति। अन्यत्र गन्तव्यं चेत् अन्यद् भवति। इन्द्रियाणां वृत्तिप्रतिबन्धः इत्युक्तौ स्वतःसिद्धः पदार्थो भवति। इतोपि ब्रह्मज्ञानिनां तु सः स्वतःसिद्धः स्वरूप एव भवति इति तादृशम् उच्यते। तत्र पश्यतु, विप्राणाम् इत्युक्तौ ब्राह्मणानां विनयः विनीतत्वं स्वाभाविकम्। तद् अस्माभिः पूर्वं चिन्तितं खलु। अत्र विशिष्य अत्र ब्राह्मणशब्दः ब्रह्मज्ञानिपरः। विप्राणां ब्राह्मणानां विनयः विनीतत्वं स्वाभाविकं यदेतत् आत्मस्वरूपेण अवस्थानं। विनीतत्वं विप्राणां विनयः स्वाभाविकः। विनयो नाम विनीतत्वम् आत्मरूपेण अवस्थानम्। आत्मरूपेण अवस्थानं तत् स्वाभाविकम्। किञ्च एषः विनयः शमोऽपि एषः एव प्राकृतः। नाम इदानीं विप्राणां विनयो ह्येष शमः प्राकृत उच्यते इति विनयस्य शमस्य च ऐक्यमपि सम्पादितम्। यद्यपि शमो नाम इन्द्रियनिग्रहः, तथापि तस्य फलम् अन्ततो गत्वा किं भवति? आत्मस्वरूपेण अवस्थानम् इत्येव खलु। अतः अनयोः ऐक्यं कर्तुं शक्यते, विनयस्य शमस्य च। एष विनयः शमोऽपि एषः शमोऽपि एष एव प्राकृतः स्वाभाविकः अकृतकः इत्युच्यते। अकृतकः क्रियाजन्यः यत्नसाध्यो न भवति, स्वाभाविकः अस्ति शमः। एवं दमोऽप्येष एव प्रकृतिदान्तत्वात् स्वभावतः एव उपशान्तस्वरूपत्वात् ब्रह्मणः। इदानीं दान्तत्वं नाम
तत्र अत्र प्रकृतिदान्तत्वम् इत्युक्तम्। नाम दान्तो नाम योग्यम् इति। किमर्थं योग्यम् इत्युक्तौ प्रकाशयोग्यम्। इदानीं प्रकाशयोग्यं तत् स्वभावतः स्वतः सिद्धः वर्तते, आं वा न वा? अनावृतस्वभाव आवरणाभावयोग्यत्वं वा प्रकाशयोग्यत्वं वा इत्यादिकं सर्वमपि ब्रह्मणि स्वभावसिद्धं प्रकृतिसिद्धम्। अतः प्रकृतिदान्तत्वात् अयमपि स्वाभाविकः एव दमो नाम। च विनीतत्वं वा भवतु, शमः वा भवतु, दमो वा भवतु, सर्वमपि ब्रह्मज्ञानिनां स्वरूपमेव, अतिरिक्तं यत्नसाध्यं किमपि नास्ति। एवं यथोक्तं स्वभावोपशान्तं ब्रह्म विद्वान् शमम् उपशान्तिं स्वाभाविकीं ब्रह्मस्वरूपतां व्रजेत स्वरूपेण अवतिष्ठेत इत्यर्थः। सम्यक्। एवञ्च वस्तुतः सर्वोऽपि ब्रह्मज्ञानी एतादृशस्वभावः भवति। अतः योऽपि मुमुक्षुः ब्रह्मज्ञानी भवितुम् इच्छति सोऽपि एवं कर्तव्यं, तेनापि इदं कर्तव्यम्। इदं सर्वं स्वरूपमेव, विनीतत्वं वा शमो वा दमो वा सर्वमपि मत्स्वरूपमेव इति विचिन्त्य सर्वमपि यत्नादिकं त्यक्त्वा एवं शमं व्रजेत् ब्रह्मस्वरूपे एव अवतिष्ठेत, व्रजेत् ब्रह्मस्वरूपेण अवतिष्ठेत इति श्लोकार्थः। एवञ्च अतिरिक्तं कर्तव्यम् इति विचिन्त्य नियुक्तः सन् न कर्तव्यं ब्रह्मज्ञानिना। इदं सर्वं स्वभावजम् इति विचिन्त्य बाह्यप्रयत्नानां त्यागः कर्तव्यः। तेन एतादृशं फलं स्वतः एव सिद्ध्यति। अनन्तरं सवस्तु सोपलम्भं च द्वयं लौकिकमिष्यते, अवस्तु सोपलम्भं च शुद्धं लौकिकमिष्यते। अवस्तुत्व अनुपलम्भं च अवस्त्वनुपलम्भं च लोकोत्तरमिति स्मृतं। ज्ञानं ज्ञेयं च विज्ञेयं सदा बुद्धैः प्रकीर्तितम्। भवतु इदानीं किम् एतत्त्रयम् अपि आदाय, नाम जाग्रत् स्वप्न सुषुप्ति इति अवस्थात्रयमपि आदाय तत्र किं किं वैलक्षण्यम् उच्यते इति लक्षणवत् किञ्चित् कथयित्वा अग्रे तदुपरि उपन्यासः चलति। अतः प्रथमम् अवस्थात्रयम् आदाय किञ्चित् स्वरूपप्रदर्शनं क्रियते। वैलक्षण्यं किमस्ति परस्परम्। एवं अन्योन्यविरुद्धत्वात् संसारकारणानि रागद्वेष दोषास्पदानि प्रवादुकानां दर्शनानि। प्रवादुकानां दर्शनानि कीदृशानि सन्ति? परस्परविरुद्धत्वात् संसारकारणानि रागद्वेषास्पदानि। यतः परस्पर विरुद्ध अर्थबोधकत्वे परस्पर रागद्वेषादिकम् आगच्छति खलु, अम्ब न वा? इदानीम् अयं मम सिद्धान्तः इति सिद्धान्ते रागः, परसिद्धान्ते तु स्वविरुद्धत्वात् द्वेषः इति रागद्वेषजनकत्वेन संसारकारणमेव भवति प्रवादुकानाम् इतरेषां तन्त्राणि। अतः मिथ्यादर्शनानि तानि इति तद्युक्तिभिरेव दर्शयित्वा चतुष्कोटिवर्जितत्वात् रागादिदोष अनास्पदं स्वभावशान्तम् अद्वैतं दर्शनमेव सम्यक् दर्शनम् इत्युपसंहृतम्। एतावता किं कृतम्? एवञ्च नाम तेषामेव युक्तिभिः तेषां दर्शनानां परस्परविरुद्धत्वं दर्शयित्वा रागद्वेषास्पदत्वात् संसारकारणत्वं प्रतिपाद्य वेदान्तदर्शनमेव रागद्वेषादिरहितत्वात् शुद्धं अमिथ्याभूतं सम्यक् दर्शनम् इति विषयः तत्र उपसंहृतः। चतुष्कोटिवर्जितत्वात् रागादिदोष अनास्पदत्वात् स्वभावशान्तत्वात् अद्वयं दर्शनं सम्यक् दर्शनम् इति एतावत्पर्यन्तम् उक्त्वा उपसंहृतम्। अथेदानीं
स्वप्रक्रिया प्रदर्शनार्थः आरम्भः सवस्तु स्वप्रक्रिया प्रदर्शनार्थः एतावत्पर्यन्तं परेषां युक्तिभिः परेषां नाम एतेषां युक्तिभिः अन्येषां खण्डनम् अन्येषां युक्तिभिः एतेषां खण्डनं नाम साङ्ख्ययुक्तिभिः नैयायिकानां नैयायिकयुक्तिभिः साङ्ख्यानां बौद्धयुक्तिभिः इतरेषाम् इति रीत्या परस्पर खण्डनं ते कथं कुर्वन्ति इति दर्शयितुं केवलं नाम संसारकारणत्वं प्रदर्शयितुम् इदानीं स्वसिद्धान्तः अत्र निरूप्यते हम्म, किमिति सवस्तु सोपलम्भं च इति हम्म, हम्म, वस्तुना सह वर्तते इति सवस्तु तत्र उपरि उपरि प्रथमं पश्यतु तदनन्तरं पठामः सम्यक् अवगम्यते सवस्तु नाम वस्तुना सह वर्तते नाम जागृत्काले वस्तु दृश्यते खलु बाह्यं वस्तु भवति नाम व्यावहारिकं वस्तु बाह्यं वस्तु भवति तेन वस्तुना सह वर्तते इति कृत्वा सवस्तु जाग्रत् एवं सोपलम्भं तदीय उपलम्भं च वर्तते नाम बाह्यविषय ज्ञानमपि जाग्रत्काले भवति इति कृत्वा सवस्तु सोपलम्भं च जाग्रद्बोधः जाग्रत् स्वप्ने तु विषयः न भवति विषयशून्यं ज्ञानमात्रं भवति नाम जाग्रत्काले यथा बाह्यं वस्तु वर्तते तथा तु न भवति खलु प्रातिभासिकं भवति व्यावहारिकमपि न तिष्ठति अतः अवस्तु सोपलम्भं वस्तु न भवति किन्तु सोपलम्भं भवति उपलम्भः ज्ञानं तु भवत्येव सुषुप्तौ तु कीदृशमस्ति अवस्तु अनुपलम्भं वस्तु अपि न भवति लौकिकज्ञानमपि न भवति तत्र शुद्धचैतन्यप्रकाशमात्रं भवति अज्ञानमपि भवति सः अन्यः विषयः किन्तु द्वैतपदार्थदर्शनं तु न भवति खलु अतः अवस्तु अनुपलम्भं च इति तत्र प्रतिपादितम् इत्युक्त्वा ज्ञानं ज्ञेयं विज्ञानं सदा बुद्धैः प्रकीर्तितम् इति विषयः भवतु तदग्रे इदानीम् एतावत्पर्यन्तम् अवगतं खलु अवस्थात्रयम् एवं परस्परविलक्षणं दृश्यते तदुक्तमेते सवस्तु संवृत्ति नाम संवृत्ति वस्तु संवृत्ति इति पूर्वम् अस्माभिः चिन्तितं खलु व्यावहारिकं वस्तु संवृत्ति इति उच्यते नाम अविद्याकल्पितं बाह्यं वस्तु जागृत्काले वर्तते किन्तु तद् वस्तु न सत्यम् अपि तु मिथ्याभूतमेव इति दर्शयितुं तत्र संवृत्ति इत्युक्तं भवति सवस्तु संवृत्ति सता वस्तुना सह वर्तते इति सवस्तु तथा च उपलब्धिः उपलम्भः तेन सह वर्तते इति सोपलम्भं च शास्त्रादि सर्वव्यवहारास्पदं ग्राह्यग्राहकलक्षणं द्वयं लौकिकं लोकादनपेतं लौकिकं जागरितम् इत्येतत् सोपलम्भम् इत्युक्तौ शास्त्रादि सर्वव्यवहारास्पदं ग्राह्यग्राहकलक्षणं द्वयम् अवगतं खलु ग्राह्यग्राहकलक्षणं ज्ञानं सर्वं तत्र वर्तते इति कृत्वा सवस्तु सोपलम्भं च लौकिकं लौकिकं नाम लोकादनपेतं लौकिकं जाग्रत् इत्यर्थः अनन्तरं किमस्ति अवस्तु सोपलम्भं च शुद्धं लौकिकम् इष्यते एवं एवं लक्षणं जागरितमिष्यते वेदान्तेषु भवतु अवस्तु संवृतेरपि अभावात् सोपलम्भं वस्तुवत् वस्तुवत् वस्तुवद् उपलम्भनम् उपलम्भः असत्यपि वस्तुनि तेन सह वर्तते इति सोपलम्भं च इदानीं स्वप्नकाले नाम जाग्रत्काले यथा संवृत्तिवस्तु अज्ञानकल्पितं वस्तु वर्तते तद्वत् व्यावहारिकं वस्तु नास्ति स्वप्ने खलु व्यावहारिकं वस्तु स्वप्ने नास्ति नास्ति चेदपि अस्ति इति वद् भाति व्यावहारिकवस्तुनः अभावेपि व्यावहारिकं वस्तु अस्ति इति वत् स्वप्ने भाति इति कृत्वा अत्र अवस्तु सोपलम्भं च इत्युच्यते वस्तुवद् उपलम्भनं
वस्तुवद् उपलम्भनम् उपलम्भः असत्यपि वस्तुनि तेन सह वर्तते इति सोपलम्भं च शुद्धं केवलं प्रविभक्तं जागरितात् स्थूलात् लौकिकं सर्वप्राणि साधारणत्वादिश्यते स्वप्ने नाम शुद्धं लौकिकम् इत्युक्तं नाम लौकिकात् किञ्चित् बहिरागतं वस्त्वभावात् च ईषत् शुद्धमिव तत्र वस्तु वर्तते बाह्यं वस्तु वर्तते इति कृत्वा तत् अशुद्धं जाग्रत् स्वप्नस्तु जाग्रदपेक्षया ईषत् शुद्धः वर्तते कुतः वस्तुनः अभावात् इति अतः शुद्धं लौकिकम् इति अस्य नाम स्थापितम् भवतु अनन्तरम् अवस्तु अनुपलम्भं च लोकोत्तरम् इति स्मृतम् अवस्तु अनुपलम्भं च ग्राह्यग्रहण वर्जितम् इत्येतत् लोकोत्तरम् अत एव लोकातीतम् इदं लोकातीतम् इत्यपि अस्य नाम तत्र ग्राह्यग्राहकलक्षणः कोऽपि न भवति ग्राह्यं न भवति ग्राहकमपि ज्ञानं न भवति तादृशम् नाम ज्ञानं नाम अत्र आत्मस्वरूपज्ञानमिति न चिन्तनीयं साक्षिज्ञानं वा अत्र नाम सुषुप्तिकाले आत्मस्वरूपभूतं ज्ञानं वर्तते साक्षिज्ञानं किन्तु अन्तःकरणवृत्तिरूपं तु ज्ञानं नास्ति अन्तःकरणवृत्तिरूपस्य खलु लोके ज्ञानत्वव्यवहारः अस्ति अतः तादृशं ज्ञानं नास्ति इति कृत्वा अनुपलम्भम् इत्युच्यते नाम वस्तु अस्ति इत्यपि बुद्धिर्न जायते अवगतं खलु स्वप्ने वस्तु अस्ति इति बुद्धिर्जायते अत्र तु वस्तु अस्ति इति बुद्धिः अपि नैव भवति हम्म हम्म ग्राह्यग्रहणविषयो हि लोकः तदभावात् सर्वप्रवृत्तिबीजं सुषुप्तम् इत्येतदेवं स्मृतं सोपायं परमार्थतत्त्वं लौकिकम् शुद्धलौकि शुद्धलौकि शुद्धलौकिकं लो लोकोत्तरं तत्र एवम् अन्वयः ग्राह्यग्राहक ग्राह्यग्रहणविषयो हि लोकः तदभावात् सर्वप्रवृत्तिबीजं सुषुप्तम् इत्येतदेवं स्मृतं सोपायं परमार्थतत्त्वम् इत्येतावत्पर्यन्तम् अत्र वाक्यम् तदनन्तरम् अपरं वाक्यमेवं स्थापनीयम् अत्र बहवः दोषाः सन्ति अत्र पुस्तके मदीय पुस्तके भवतु इदानीम् एतावत्पर्यन्तं सुषुप्तं नाम किम् इति अवगतं खलु एवञ्च इदानीं ज्ञानं ज्ञेयं च विज्ञानं सदा बुद्धैः प्रकीर्तितम् इति वाक्यस्य द्रष्टव्यम् भवतु शुद्धलौकिकं लोकोत्तरं लौकिकं शुद्धलौकिकं लोकोत्तरं क्रमेण येन ज्ञानेन ज्ञायते तज्ज्ञानं तज्ज्ञानम् अत्र किमस्ति ज्ञानं ज्ञेयं विज्ञानं सदा बुद्धैः प्रकीर्तितम् इति त्रयम् उक्तम् ज्ञानं नाम किं ज्ञेयं नाम किं विज्ञेयं नाम किम् इति इदानीं भेदः वक्तव्यः तत्र प्रथमतः ज्ञानं नाम किम् इत्युक्तौ एतावत्पर्यन्तं यत् लौकिकं शुद्धलौकिकं लोकोत्तरम् इति त्रयं कथितं तत् येन ज्ञानेन ज्ञातुं शक्यते तत् ज्ञानं तत् ज्ञानम् इति उच्यते प्रकृतिः अवगतं खलु तत् ज्ञानं भवतु एवञ्च किमस्ति ज्ञानं ज्ञेयं विज्ञेयम् इति वर्तते खलु नाम इदं सर्वं इदं त्रयमपि येन ज्ञायते तत् ज्ञानं ज्ञानमस्ति इत्युक्तौ ज्ञानविषयं तत्त्रयं लौकिकं शुद्धलौकिकं लोकोत्तरम् इति त्रयं ज्ञेयं भवति तद्विषयकं ज्ञानं ज्ञानम् इत्युक्तं नाम तत्त्रयं ज्ञेयम् इत्युच्यते ज्ञेयम् एतान्येव त्रीणि एतद्व्यतिरेकेण ज्ञेयानुपपत्तेः सर्वमपि अत्रैव अन्तर्भवति
लौकिके वा शुद्धलौकिके वा सुषुप्तौ वा नाम सर्वं यद्यद् दृश्यं वर्तते दृश्यं सर्वमपि अवस्थात्रये एव अन्तर्भवति एतद् बहिर्भूतं ज्ञेयं किमपि नास्ति सर्वप्रवादुककल्पितवस्तुनः अत्रैव अन्तर्भावात् अत्रैव अन्तर्भावात् इति एतावत्पर्यन्तं जातम् विज्ञेयं परमार्थसत्यं तुर्याख्यम् अद्वयम् अजम् आत्मतत्त्वम् इत्यर्थः तत्र ज्ञानं ज्ञेयम् इति द्वयमस्ति खलु तदनन्तरं विज्ञेयम् इति यदुक्तं तत् परमार्थतत्त्वं नान्यत् इति वदन्ति तदेव अद्वयं शान्तम् इति भवति अनन्तरं किमस्ति सदा सदा सर्वदैव एतल्लौकिकादि विज्ञेयान्तं बुद्धैः परमार्थतत्त्वदर्शिभिः प्रकीर्तितं परमार्थतत्त्वदर्शिभिः एतत्त्रयम् एवं प्रकीर्त्यते एवं विभज्य नाम ज्ञानं ज्ञेयं विज्ञेयम् इति त्रयं विभज्य ज्ञानम् इत्युक्तौ लौकिकं ज्ञानं सर्वमपि मिलित्वा ज्ञेयम् इत्युक्तौ लौकिकविषयाः नाम अवस्थात्रयविषयाः विज्ञेयम् इत्युक्तौ एतत् सर्वव्यतिरिक्तं ब्रह्म अधिष्ठानभूतं ब्रह्म एतत्त्रयं ज्ञातव्यं सम्यक् ज्ञाने च त्रिविधे ज्ञेये क्रमेण विदिते स्वयं सर्वज्ञता हि सर्वत्र भवतीह महाधियः ज्ञाने च लौकिकादि विषये ज्ञेये च लौकिकादौ त्रिविधे पूर्वं लौकिकं स्थूलं तदभावेन पश्चात् शुद्धं लौकिकं तदभावेन लोकोत्तरम् इत्येवं क्रमेण स्थानत्रय अभावेन परमार्थसत्ये तुर्ये अद्वये अजे अभये विदिते स्वयमेव आत्मस्वरूपमेव सर्वज्ञता सर्वश्चासौ ज्ञश्च सर्वज्ञः तद्भावः सर्वज्ञता किमस्ति ज्ञाने ज्ञेये ज्ञाने च त्रिविधे ज्ञाने त्रिविधे च ज्ञेये क्रमेण विदिते किं भवति पूर्वोक्तं यद्वर्तते तत्सर्वमपि क्रमशः अवरोहक्रमेण सर्वमपि ब्रह्मस्वरूपे विलीनं यथा स्यात् तथा अवगम्य यदा ब्रह्मतत्त्वम् अवगच्छति तदा किं भवति तस्य सर्वज्ञता आगच्छति अवगतं नाम सर्वमपि ब्रह्मणि लयं कृत्वा तत्सर्वं ज्ञातव्यं भवति तदेव क्रमेण स्थानत्रयाभावेन परमार्थसत्ये तुर्ये अद्वये अजे अभये विदिते स्वयमेव आत्मस्वरूपमेव सर्वज्ञता भवति सर्वज्ञता स्वयमेव सिद्धं भवति इह अस्मिन् लोके भवति महाधियः महाबुद्धेः सर्वज्ञता हि सर्वत्र भवति हि महाधियः इत्युक्तं खलु महाबुद्धेः एवमेव स्थितिः सर्वज्ञता सिद्धिः भवति सर्वलोकातिशय वस्तु विषय बुद्धित्वात् एवं विधः सर्वत्र सर्वदा भवति अवगतं सर्वलोकातीत वस्तु विषयक बुद्धित्वात् अयं सर्वज्ञः इत्युच्यते अयं सर्वदैव सर्वज्ञः भवति सकृद्विदिते स्वरूपे व्यभिचाराभावात् इत्यर्थः एकवारं ब्रह्मतत्त्वं ज्ञातं चेदलं पुनः पौनःपुन्येन ज्ञातव्यमित्यपेक्षा नास्ति तत्सर्वं सम्यक् एकवारम् अवगतं ब्रह्मतत्त्वम् एकवारं सम्यक् अवगतं तर्हि तस्य सर्वज्ञता आगच्छत्येव तत्र व्यभिचारः न भवति नाम ब्रह्मज्ञानमस्ति सर्वज्ञता नास्ति इति तु प्रसक्तिर्न भवति इति अत्र प्रतिपादितं न हि परमार्थविदः ज्ञानोद्भवाभिभवौ स्तः यथा अन्येषां प्रवादुकानां नाम यथा ब्रह्मज्ञानम् एकवारम् आगतं चेत् पुनः ततः च्यवनं न भवति यथा लौकिकानां पठनानन्तरं लौकिकविषयाणां पठनानन्तरं ज्ञानम् आगच्छति तदनन्तरं किं भवति पुनः विस्मृतिः भवति अथवा विषयान्तरग्रहणमात्रेण इदं कदाचित् इतः च्यवनं भवति
किन्तु परमार्थतत्त्वविषये तथा न भवति, सर्वदा तत् ज्ञातमेव भवति। ततः प्रच्यवनमिति नैव भवति, यतः दृढाभ्यासेन जातं खलु इदं। दृढाभ्यासेन जातम् इदं ज्ञानं तथा प्रच्युतिं न जनयिष्यति, तथा प्रच्युतो न भवति। प्रच्युतं न भवति ज्ञानं। भवतु, अनन्तरं पठामः। किमस्ति? हे हेयज्ञेया अ, हेयज्ञेयाप्यपक्यानि हेयज्ञेयाप्यपाक्यानि विज्ञेयान्यग्र अग्रयाणतः विज्ञेयान्यग्रयाणतः तेषाम् अन्यत्र विज्ञेयात् उपलम्भः त्रिषु स्मृतः। लौकिकादीनां क्रमेण ज्ञेयत्वेन निर्देशात् अस्तित्वशङ्का परमार्थतः मा भूत् इत्याह। इदानीं त्रयम् अस्ति इति प्रकीर्तितं खलु, तर्हि सत्यं सर्वं एतत् लौकिकं शुद्धलौकिकं नाम जाग्रत् स्वप्न सुषुप्त्यादिकं सर्वमपि वस्तुतः अस्ति इति भ्रमः स्यात्। तद्वारणाय इदमुच्यते। हेयानि च लौकिकादीनि त्रीणि जागरित स्वप्न सुषुप्तानि आत्मन्यसत्त्वेन रज्ज्वां सर्पवत् हातव्यानि इत्यर्थः। रज्जौ सर्पबुद्धिः जाता चेत् किं क्रियते? तद् यथा निर्गच्छति तथा अस्माभिः क्रियते। एवमेव अत्र आत्मनि अविद्यमानानि अवस्थात्रयाणि आगतानि। अतः किं कर्तव्यम्? अवस्थात्रयम् आत्मनि अविद्यमानम् आगतं, तर्हि किं कर्तव्यं? तस्य हानिः यथा स्यात्, भ्रमनिवृत्तिः यथा स्यात् तथा कर्तव्यम्। ज्ञेयमिह चतुष्कोटिवर्जितं परमार्थतत्त्वं। तत्र किमस्ति? हेय ज्ञेय आप्य पाक्यानि इति वर्तते खलु। तत्र हेयानि इत्युक्तौ लौकिकविषयानि लौकिकविषयाः हेयाः। अतः हे शब्देन लौकिकपदार्थाः विशिष्य अवस्थात्रयं यत् आत्मनि कल्पितं तद् गृह्यते, तद् हेयम् इत्युच्यते। ज्ञेयम् इत्युक्तौ शुद्धं परमात्मतत्त्वम्। अनन्तरम् आप्यम्। आप्यं नाम किम्? आप्यानि आप्तव्यानि त्यक्तबाह्यैषणात्रयेण भिक्षुणा पाण्डित्यबाल्यमौनाख्यानि साधनानि। त्यक्तबाह्यैषणेन भिक्षुणा इत्युक्तौ सन्यासिना साधकेन एतत्रयं बाल्यपाण्डित्यमौनाख्यानि नाम श्रवणमनननिधिध्यासनाख्यानि साधनानि आप्यानि स्वीकार्याणि भवन्ति। अनन्तरं पाक्यानि। पाक्यानि रागद्वेषमोहादयः दोषाः कषायाख्यानि पक्तव्यानि। पाकः नाम सम्यक् पाकानन्तरं यथा वृक्षात् फलं पतितं भवति खलु, तथा रागद्वेषादीनां सम्यक् पाकं सम्पाद्य मनोरूपात् वृक्षात् पतनं यथा स्यात् तथा सम्पादनीयम्। अतः एतानि पाक्यानि। पक्वं भवेत् एतेषां यथा तथा कर्तव्यम्। सर्वाण्येतानि हेय ज्ञेय आप्य पाक्यानि विज्ञेयानि भिक्षुणा उपायत्वेन ज्ञेयानि विज्ञेयानि ज्ञातव्यानि इत्यर्थः। नाम इदं चतुष्टयमपि हेय ज्ञेय आप्य पाक्य एतत् चतुष्टयमपि ब्रह्मज्ञानिना ज्ञातव्यानि भवन्ति साधकेन। अग्रयाणतः प्रथमतः नाम अग्रयाणतः प्राथम्येन तदेव कर्तव्यम्। प्रप्रथमं ज्ञानिना किं कर्तव्यम्? एतत् चतुष्टयं ज्ञातव्यं भवति। अग्रयाणतः अग्रं गत्वा इदमेव कर्तव्यम्। तेषां हेयादीनाम् अन्यत्र विज्ञेयात् परमार्थसत्यं विज्ञेयं ब्रह्म एकं वर्जयित्वा तेषाम् अन्यत्र विज्ञेयात् उपलम्भस्त्रिषु स्मृतः इत्युक्तं खलु। तेषाम् अन्यत्र विज्ञेयात् नाम तेषां चतुर्णां मध्ये विज्ञेयं यद् ब्रह्म वर्तते तदन्यत्र नाम तत् त्यक्त्वा अतिरिक्तानां त्रयाणां किं कर्तव्यं? वर्जयित्वा उपलम्भनम् उपलम्भः अविद्याकल्पना मात्रम्। अवगतम्?
नाम ब्रह्ममात्रं वर्जयित्वा अन्यत्र सर्वत्रापि आभासत्वं ज्ञातव्यम् आविद्यकमिदं सर्वम् इति ज्ञातव्यम् हेयाप्यवाक्येषु त्रिष्वपि स्मृतः ब्रह्मविद्भिः न परमार्थसत्यता त्रयाणाम् इत्यर्थः नाम एतत् त्रयमपि न परमार्थसत्यम् अपि तु आभासमात्रमेव इति ज्ञातव्यम् अनन्तरं किमस्ति प्रकृत्याकाशवद् ज्ञेयाः सर्वे धर्मा अनादयः विद्यते न हि नानात्वं तेषां क्वचन किञ्चन इति भवति इदानीम् आत्मविषये उच्यते वस्तुविषये जातं खलु इदानीम् आत्मविषये कथ्यन्ते भवतु मदुक्तं सम्यक् ज्ञायते खलु नाम श्रूयते खलु यदि डिस्टर्बेन्स् आगतं तर्हि पृच्छतु पुनः एकवारं वदामि परमार्थतस्तु प्रकृत्या स्वभावतः आकाशवत् आकाशतुल्याः सूक्ष्म निरञ्जन सर्वगतत्वैः सर्वे धर्माः आत्मानः ज्ञेयाः मुमुक्षुभिः अनादयः नित्याः अवगतं खलु सर्वे आत्मानः आकाशतुल्याः कथम् आकाशतुल्यत्वं निरञ्जनत्वं नित्यत्वं व्यापकत्वं सर्वगतत्वम् इत्यादि धर्मैः आकाशतुल्यत्वं सर्वासु सर्वत्र आत्मसु ज्ञातव्यम् आत्मसु एवं ज्ञातव्यं वर्तते बहुवचनकृत भेदाशङ्कां निराकुर्वन्नाः क्वचन किञ्चन इत्यादिकम् भवतु तत्र किमस्ति इदानीम् अत्र किमुक्तं सर्वे धर्माः अनादयः इत्युक्तं सर्वे धर्माः इत्युक्तौ आत्मानः इति इदानीं तर्हि आत्मभेदः सत्यो वा एके एव खलु आत्मभेदो वर्तते वा तर्हि सर्वे भिन्नाः वा इति शङ्का भवति खलु अतः शङ्का निवारणार्थं नाम लोकप्रसिद्धं भेदमनूद्य तैः किमुक्तं सर्वे धर्माः इत्युक्तम् अन्यथा आत्मा इति केवलम् उच्यते चेत् परमात्मैव सत्यः निरञ्जनः आकाशतुल्यः जीवात्मानः आकाशतुल्याः नित्यनिरञ्जनाः अनादयः न भवन्ति इति कदाचित् भ्रमः स्यात् अतः तद्वारणाय किं क्रियते इत्युक्तौ आत्मानः इति बहुवचनप्रयोगः कृतः इदानीं सर्वेषाम् आत्मनाम् आकाशतुल्यत्वं वर्तते इत्युक्तं तर्हि आत्मभेदः उक्तः भवति खलु इति चेत् तत्र एवम् उच्यते पुनः विद्यते न हि नानात्वं तेषां क्वचन किञ्चन तेषां नानात्वं भेदः क्वचन किञ्चन नैव वर्तते भवतु क्वचन किञ्चन किञ्चित् अणुमात्रमपि तेषां न विद्यते नानात्वम् आत्मनां नानात्वं नास्ति आदिबुद्धाः प्रकृत्यैव सर्वे धर्माः सुनिश्चिताः यस्यैवं भवति क्षान्तिः सोमृतत्वाय कल्पते इति आदिबुद्धाः प्रकृत्यैव नाम इदानीम् आत्मतत्त्वं ज्ञातव्यं खलु आत्मतत्त्वं ज्ञातव्यं चेत् इदानीम् आत्मतत्त्वज्ञानं तर्हि इदानीं नाम कृतकं वा इत्युक्तौ वस्तुतः ते सर्वेपि प्रकृत्यैव आदिबुद्धाः आदावेव बुद्धाः स्वयं प्रकाशत्वात् सर्वे धर्माः सुनिश्चिताः अतः यस्य एवं रीत्या क्षान्तिः भवति एवं ज्ञातुं समर्थता यस्य भवति सः अमृतत्वाय कल्पते इत्यर्थः तदेव पश्यतु ज्ञेयतापि धर्माणां संवृत्त्यैव न परमार्थतः इत्याह आत्मतत्त्वं ज्ञेयं ब्रह्मतत्त्वं ज्ञेयम् इत्युच्यते खलु ज्ञेयतापि तस्य संवृत्त्यैव नाम व्यावहारिकमेव तस्य विषयत्वं वस्तुतः विषयत्वं नास्ति ज्ञेयत्वं नास्ति यस्मात् आदौ बुद्धाः आदिबुद्धाः प्रकृत्यैव स्वभावतः एव यथा नित्यप्रकाशरूपः सविता एवं नित्यबोधस्वरूपाः आत्मानः यथा सवितुः आदिबुद्धत्वं सदैव ज्ञातत्वम् एवमेव आत्मनामपि वर्तते स्वयं ज्योतिष्वादेव सर्वे धर्माः नाम सर्वे आत्मानः इत्यर्थः सर्वत्रापि धर्मशब्दस्य आत्मा परत्वम् उक्तं खलु न च तेषां निश्चयः कर्तव्यः नित्यनिश्चितस्वरूपाः इत्यर्थः सर्वे धर्माः सुनिश्चिताः पूर्वमेव निश्चिताः इदानीं नूतनतया कर्तव्यं किमपि नास्ति न च तेषां न न सन्दिह्यमानस्वरूपाः
एवं नैवञ्च तेषां नाम वस्तुस्थितिः उच्यते नाम परमार्थद्रष्टुः नाम ज्ञानिनः स्थितिः कथं वर्तते इति वदन्ति तेषाम् आत्मस्वरूपे एवं वा नैवं वा इति सन्देहादिकमपि न भवति यस्य मुमुक्षोः एवं यथोक्तप्रकारेण सर्वदा बोधनिश्चयनिरपेक्षता आत्मार्थं परार्थं वा यथा सविता नित्यं भवतु एवञ्च लौकिकानां सर्वेषाम् एवं रीत्या निश्चयः न भवति यस्य मुमुक्षोः एतादृशनिश्चयः वर्तते आत्मार्थं वा परार्थं बोधयितुम् आत्मार्थं बोधयितुं वा तस्य बोधनिश्चयनिरपेक्षता भवेत् भवति च ज्ञानिनः निश्चयापेक्षा नास्ति पूर्वमेव निश्चितम् इदानीं नूतनतः निश्चयः कर्तव्यः एकवारं दृष्ट्वा वदामि इत्यादिकं न भवति तस्य नाम अस्माकं भवति खलु इदानीम् अत्र क्वचित् पाठे एवं अयं विषयः न ज्ञातः अत्र सन्देहः अस्ति वदतु इति कदाचित् प्रश्नः आगच्छति चेत् एकवारं दृष्ट्वा वदामि इति कदाचित् आगच्छति मुखात् नाम न ज्ञातं तद् एतावता न निश्चितं सः विषयः न निश्चितः दृष्ट्वा वदामि इति यथा अस्माकं भवति तथा मुमुक्षूणां नाम ब्रह्मज्ञानिनां तथा आत्मस्वरूपविषये इदानीं निश्चयः सम्पादनीयः इति न भवति निश्चितमेव तैः अनादिबुद्धाः आत्मानः तेषां विषये आत्मानः अनादिबुद्धाः इदानीं नूतनतया निर्णयं सम्पादयितुं तत्र किमपि नास्ति यथा सविता नित्यं नित्यं प्रकाश यथा सविता नित्यं प्रकाशान्तरनिरपेक्षः स्वार्थं परार्थं च इत्येवं भवति एवमेव प्रकृतेपि नाम सवितुः स्वार्थ नाम सवितुः स्वरूपनिर्णयाय स्वार्थं परार्थं वा आत्मार्थं वा अन्यार्थं वा तत्र प्रकाशान्तरापेक्षा यथा नास्ति तथैव ब्रह्मज्ञानिनोऽपि प्रकाशान्तरापेक्षा नास्ति आत्मनिश्चयार्थं स्वार्थं परार्थं वा उभयथापि भवति तत्र क्षान्तिः इत्युक्तं खलु क्षान्तिर्नाम बोधकर्तव्यता निरपेक्षता सर्वदा स्वात्मनि सोऽमृतत्वाय कल्पते मोक्षाय समर्थो भवति यस्य एतादृशी क्षान्तिः निश्चय निरपेक्षता भवति सः अमृतत्वाय कल्पते तस्यैव मोक्षे अधिकारः तस्यैव मोक्षः लभ्यते भवतु आदिशान्ताः ह्यनुत्पन्नाः प्रकृत्यैव सुनिर्वृताः सर्वे धर्माः समाभिन्नाः अजं साम्यं विशारदं भवतु एतावत्पर्यन्तं किम् उक्तम् आदिबुद्धाः इत्युक्तं खलु तद्वदेव आदिशान्ताः आत्मानः इति इदानीम् उच्यते तथा नापि शान्तिकर्तव्यता आत्मनि इत्याह यस्मात् आदिशान्ताः नित्यमेव शान्ताः अनुत्पन्नाः अजाश्च प्रकृत्यैव सुनिर्वृत्ताः सुष्ठु उपरतस्वभावाः आत्मानः एते अनुत्पन्नाः नित्यमेव शान्ताः सुष्ठु उपरतस्वभावाः एते सर्वे धर्माः समाश्च अभिन्नाश्च समाभिन्नाः अत्र सर्वे धर्माः समाभिन्नाः इत्युक्तं खलु तत्र कर्मधारयः ग्राह्यः समाश्चते अभिन्नाश्च समाभिन्नाः साम्यं वर्तते अभिन्नत्वं च वर्तते इति वस्तुतः साम्यम् अभिन्नत्वम् उभयम् एकमेव साम्यम् अभिन्नत्वम् उभयमपि एकत्वमेव बोधयति किन्तु अत्र एवं ज्ञातव्यम् अभिन्नत्वं नाम भेदराहित्यम् एकत्वं साम्यं नाम धर्म विलक्षणधर्मवत्वमपि नास्ति इति वैधर्म्यमपि नास्ति इति तत्र सूच्यते साम्यपदेन इति ज्ञातव्यं वस्तुतः अनयोः भेदो नास्ति साम्यं नाम एकत्वम् अभिन्नत्वमपि एकत्वमेव भवति
समाभिन्नाः अजं साम्यं विशारदम् अजं साम्यं विशारदम् विशुद्धम् आत्मतत्त्वं यस्मात् तस्मात् शान्तिः मोक्षो वा नास्ति न कर्तव्यः इत्यर्थः न हि नित्यैकस्वभावस्य कृतं किञ्चित् अर्थवत् स्यात् नाम इदानीं कश्चन मूर्खः अस्ति इदानीं मूर्खं पौनःपुन्येन उपदेशे पौनःपुन्येन मूर्खः उपदिष्टश्चेत् कः उपयोगः सः शतं वारं वक्तुं शतं वारम् उपदेशं श्रुत्वापि सः अन्यथा न भवति तथैव भवति मूर्खः मूर्खः एव भवति मूर्खविषये यथा नाम साम्यं न प्रतिपादयामि केवलं प्रतिपादयामि इदानीं ब्रह्मविषये शतवारं यत्किमपि करोतु तत्र परिवर्तनं किमपि न भवति यतः सदा एकरूपं ब्रह्म सदा एकरूपत्वात् ब्रह्मणः तत्र नूतनतया कर्तव्यं किमपि नास्ति तत्र प्रयोजनं न भवति किञ्चित् यत्नः क्रियते चेदपि वेस्ट् भवति कुतः ब्रह्म नित्यैकस्वभावं वर्तते अतः तत्र किञ्चित् क्रियते चेत् तस्य प्रयोजनं न लभ्यते इति अवगतं खलु ये ये यथोक्तं परमार्थतत्त्वं प्रतिपन्नाः ते एव अकृपणाः लोके कृपणाः एव अन्ये इत्याह इदानीं एतादृशं ब्रह्मज्ञानं येषां वर्तते ते एव अकृपणाः धीराः लौकिकभाषायाम् उच्यते खलु पौरुषम् इति पुरुषत्वं नास्ति वा पौरुषं नास्ति वा धीरो नास्ति वा भवान् कृपणो वा इति वस्तुतः कार्पण्यं नाम किम् इत्युक्तौ ब्रह्मज्ञानाभाव एव कार्पण्यं ब्रह्मज्ञानमेव अकार्पण्यम् इति ज्ञातव्यं धीरत्वं नाम ब्रह्मज्ञानसम्पादनमेव इति यस्मात् तत्रैव पश्यतु किमस्ति वैशारद्यं तु वै नास्ति भेदे विचरतां सदा भेदनिम्नाः पृथग्वादाः तस्मात् ते कृपणा स्मृताः यस्मात् भेदनिम्नाः भेदानुयायिनः संसारानुगाः इत्यर्थः भेदनिम्नाः इत्युक्तौ भेदम् अनुयान्ति यत्र भेदः दृश्यते तत्रैव गच्छन्ति भेदनिम्नाः यथा जलं निम्नप्रदेशं गच्छति तद्वत् भेदं दृष्ट्वा तत्र अनुयान्ति इति कृत्वा भेदनिम्नाः एते पृथग्वादाः पृथक् नाना वस्तु इत्येवं वदनं येषान्ते पृथग्वादाः द्वैतिनः इत्यर्थः तस्मात् ते कृपणाः क्षुद्राः स्मृताः कृपणाः इत्युक्तौ क्षुद्राः अल्पाः यस्मात् वैशारद्यं विशुद्धिः नास्ति तेषां भेदे विचरतां द्वैतमार्गे अविद्याकल्पिते सर्वदा वर्तमानानाम् अविद्याकल्पिते एव मार्गे सर्वदा गच्छन्ति इति कृत्वा ते अशुद्धाः अशुद्धत्वादेव कृपणाः इदानीं धैर्यं कृत्वा नूतने मार्गे प्रवेष्टुं ते असमर्थाः यद् दृश्यते मार्गः यः मार्गः दृश्यते तस्मिन्नेव मार्गे गच्छन्ति नूतनं मार्गं प्रवेष्टुं मोक्षाय प्रवेष्टुं तेषां धैर्यं नास्ति अत एव कृपणाः ते विशुद्धिर्नास्ति तेषां भेदे विचरतां द्वैतमार्गे अविद्याकल्पिते सर्वदा वर्तमानानाम् इत्यर्थः अतः युक्तमेव तेषां कार्पण्यम् इत्यभिप्रायः अहम् उक्त्वा अग्रे गच्छामि सुलभमस्ति नाम तथा भाति अतः यदि नावगम्यते तदा पृच्छतु अहं तथा वदन् अग्रे गच्छामि अस्तु आचार्य भवतु अनन्तरं किमस्ति अजे साम्ये तु ये केचित् भविष्यन्ति सुनिश्चिताः ते हि लोके महाज्ञानाः तच्च लोके न गाहते यदिदं परमार्थतत्त्वं यदिदं परमार्थतत्त्वम् अमहात्मभिः अपण्डितैः वेदान्तबहिष्ठैः क्षुद्रैः अल्पप्रज्ञैः अनवगाह्यम् इत्याह इदं सर्वं तैः ज्ञातुं न शक्यते अवगाहनं नाम ज्ञातुं शक्यं वेदान्तबहिष्ठैः इदं ज्ञातुं न शक्यते अजे साम्ये परमार्थतत्त्वे एवमेवेति ये केचित् स्त्रियादयोऽपि
सुनिश्चिताः भविष्यन्ति चित्ते एव हि लोके महाज्ञानाः निरतिशयतत्त्व विषयविज्ञानाः इत्यर्थः। नाम तत्र ते पुरुषो वा स्त्रियः वा शूद्राः वा वैश्याः वा ब्राह्मणाः वा इति भेदः कोऽपि न भवति। ये तु अजं साम्यं परमार्थतत्त्वं चित्ते ज्ञातुं प्रभवन्ति ते एव महाज्ञानिनः, इतरे अल्पबुद्धयः। तत्र अयं व्यत्यासः जातिकृतः जन्मकृतः व्यत्यासः कोऽपि न भवति इति तत्र प्रदर्श्यते। ते महाज्ञानाः निरतिशयतत्त्व विषयविज्ञानाः इत्यर्थः। तच्च तेषां वर्त्मा तेषां विदितं परमार्थतत्त्वं सामान्यबुद्धिः अन्यः लोकः न गाहते न अवतरति न विषयीकरोति इत्यर्थः। तेषां यः मार्गः वर्तते तेषां यद् विदितं वर्तते तत्त्वं, नाम तैः यद् विदितं यद् ज्ञातं तत्त्वं तत् अन्ये लौकिकाः ज्ञातुं न प्रभवन्ति। कुतः न प्रभवन्ति? तेषां बुद्धेः तादृशी शक्तिः नास्ति, एतादृश आत्मतत्त्वग्रहणाय शक्तिः नास्ति। तदेव उच्यते अत्र सर्वभूतात्मभूतस्य सर्वभूतहितस्य च देवा अपि मार्गे मुह्यन्ति अपदस्य पदैषिणः शकुनीनामिवाकाशे गतिर्नैवोपलभ्यते। तत्र पश्यतु, अयं ज्ञानी कीदृशः वर्तते? सर्वभूतात्मभूतः अस्ति खलु। तत्र यस्मिन् सर्वाणि भूत यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानन्ततो न विजुगुप्सते इति वर्तते ईशावास्ये। नाम सर्वमपि आत्मत्वेन पश्यति, आत्मानमपि सर्वत्र सर्वभूतेषु समं पश्यति। एवं यस्य सर्वभूतात्मभूतः सञ्जातः, सर्वभूतानाम् आत्मभूतः यः सञ्जातः ज्ञानी, तस्य सर्वभूतहितस्य, अयं सर्वेषां भूतानां हितः, कस्यापि अहितं न करोति। अतः सर्वभूतहितस्य अस्य ब्रह्मज्ञानिनः देवाः अपि मार्गे मुह्यन्ति। अस्य मार्गः कः वर्तते, अयं मरणानन्तरं कुत्र गच्छति इति विषये देवाः अपि मुह्यन्ति अपदस्य पदैषिणः। अपदं नाम न विद्यते पदं, मार्गः नाम चलनं, यस्य अपदः तस्य अपदस्य पदैषिणः पदं ज्ञातुं पदं ज्ञातुं ते यत्नं कुर्वन्ति। पदं ज्ञातुम् इच्छुकाः ते देवाः, अपदस्य पदं ज्ञातुम् इच्छुकाः ते देवाः मार्गे अवश्यं मुह्यन्ति एव, यतः तस्य मार्गे एव नास्ति। यथा शकुनीनाम् इव आकाशे गतिर्नैव उपलभ्यते। नाम इदानीं लौकिकविषये स्वीकरोतु। इदानीम् अस्माकं गतिमार्गः यथा लोके मार्गाः दृश्यन्ते, तद्वत् शकुनीनां पक्षिणाम् आकाशे मार्गाः केचन दृश्यन्ते वा? कश्चन गत्वा अहं तत्र वर्तमानान् मार्गान् पश्यामि इति यदि इतस्ततः अटति तर्हि उपयोगः कोऽपि भवति वा? नैव भवति, मोहः एव भवति खलु। नाम तस्य अस्माकं यथा मार्गाः सन्ति लोके प्रसिद्धाः, तथा मार्गाः पक्षिणां न सन्ति। एवमेव ज्ञानिनां लोकप्रसिद्धाः उत्क्रान्त्यादि मार्गाः नैव सन्ति, गतिमार्गाः न सन्ति इत्यभिप्रायः इत्यादि स्मरणात् भवतु। अतः लौकिकजनाः एतद्विदितं न गाहन्ते। अजेष्वजमसङ्क्रान्तं धर्मेषु ज्ञानमिष्यते यतो न क्रमते ज्ञानम् असङ्गं तेन कीर्तितम्। अत्र पश्यामि कथं महाज्ञानत्वम् इत्याह। ते महाज्ञानिनः इत्युक्तं खलु। ते महाज्ञानिनः इति कथम् उच्यते? तत्र युक्तिः का इत्युक्तौ, अजेषु अनुत्पन्नेषु अचलेषु धर्मेषु आत्मसु अजम् अचलं च ज्ञानम् इष्यते। अजम् अचलं च ज्ञानं धर्मेषु आत्मसु इष्यते। नाम आत्मविषयकं ज्ञानम् अचलं स्यात्, किञ्च अजं च स्यात्। अजम् अचलं च ज्ञानं, लोके ईदृशं ज्ञानं प्रसिद्धं वा इत्युक्तौ ब्रह्मस्वरूपज्ञानमेव तादृशं ज्ञानमिष्यते। सवितरीव औष्ण्यं
प्रकाशश्च यतः यस्मात् असङ्क्रान्तम् अर्थान्तरे ज्ञानम् इष्यते। तत्र किमस्ति? यतो न क्रमते ज्ञानम्, इदं ज्ञानं न क्रमते इतः, नाम आत्मनि आत्मतत्त्वे इदं नित्यं स्वरूपभूतं ज्ञानम् अजं वर्तते, अचलम्। इदं ज्ञानं लौकिकविषयेषु यथा न गच्छति तथा भवेत्। वस्तुतः तथैव भवति ब्रह्मज्ञानिनां। लौकिकविषयान्तरे ज्ञानं न गच्छति खलु, तदेव असङ्क्रान्तिः इत्युच्यते। असङ्क्रान्तं वर्तते, लौकिकविषयान्तरे इदं ज्ञानं न गच्छति, ब्रह्मस्वरूपभूतं ज्ञानं। यस्मात् न क्रमते अर्थान्तरे ज्ञानं तेन कारणेन असङ्गं तत् कीर्तितम् आकाशकल्पम्। विषयेषु न सङ्क्रामति चेत् किं भवति? असङ्गत्वम् आगच्छति। इदानीं विषयसहभावे सति विषयसङ्गः ज्ञानस्य भवति, विषये एव न गच्छति चेत् विषयसङ्गित्वं न भवति। एवञ्च असङ्गमिदं ज्ञानम् इत्यपि वक्तुं शक्यते। यतो न क्रमते ज्ञानम् असङ्गं तेन कीर्तितम्, यतः न क्रमते विषयान्तरेषु, अतः इदं किमुच्यते? असङ्गं ज्ञानम् इति कीर्तिते भवतु। अत्र किं कुर्मः? इतोपि चत्वारः श्लोकाः सन्ति, 15 निमेषाः भविष्यन्ति। अत्र स्थापयामो वा? मध्याह्ने कर्तुं शक्यते वा? इदानीं 5 निमेषेषु न श्रूयते आचार्य। मां वदतु, किमपि न श्रुतम्। अत्र इतोपि श्लोकचतुष्टयम् अवशिष्टम्। इदानीं समापयामि वा? नाम 15 निमेषाः भविष्यन्ति, शक्यते वा? अथवा अन्यत्र गन्तव्यं वदतु। आम्, इदानीमेव भवतु। इदानीं समापयिष्यामि वा? तत्र समापयामि, अतः क्लेशः न भवति पुनः। श्लोकचतुष्टयमेव वर्तते खलु, भवतु वा? भवतु महोदय। भवतु। अनन्तरं किमस्ति? अणुमात्रेऽपि वैधर्म्ये जायमाने विपश्चितः असङ्गता सदा नास्ति किमुत आवरणच्युतिः इति। भवतु। इदानीं ज्ञानिनां विषये किमुक्तं? ज्ञानम् असङ्गम् इत्युक्तम्। लौकिकानां तु एतद् विलक्षणमेव भवति ज्ञानं। तत् पश्यतु। इतः अन्येषां वादिनाम् अणुमात्रे अल्पेपि वैधर्म्ये वस्तुनि बहिरन्तर्वा जायमाने उत्पद्यमाने अविपश्चितः अविवेकिनः असङ्गत्वं सदा नास्ति किमुत वक्तव्यम्? आवरणच्युतिः बन्धनाशः अस्ति इति। तेषाम् इतरेषां वादिनां किमस्ति? बाह्यं वस्तु वर्तते। सिद्धान्तिनां, नाम अस्मत् सिद्धान्ते किमस्ति? बाह्यं वस्तु नास्ति। बाह्यं वस्तु नास्ति इति कृत्वा तत्र ज्ञानस्य असङ्क्रान्तिः असङ्गत्वम् इत्यादिकं वक्तुं शक्यते। अन्येषां तु किमस्ति? अन्येषां नाम इतरतान्त्रिकाणां विषये किमस्ति? ज्ञानं केवलं नास्ति, विषयाः अपि सन्ति। विषयाणां सत्त्वात् असङ्गत्वम् उपपादयितुं न शक्यते इत्यभिप्रायः। वदं खलु, असङ्गत्वं सदा नास्ति किमुत वक्तव्यम्? आवरणच्युतिः। तेषाम् असङ्गत्वमेव वक्तुं न शक्यते चेत् आवरणच्युतिः, आवरणभङ्गः भवति, अविद्यावरणं नश्यति इति वक्तुं शक्यते वा? इतरेषां वादिनां तेषां यदपेक्षिते प्रारम्भिकदशायां तदेव नास्ति, किमुत अन्तिमे यद्भवति आवरणच्युतिः तत् सम्भवति वा? नैव सम्भवति इति। तदेव पश्यतु। अणुमात्रेऽपि वैधर्म्ये जायमाने विपश्चितः असङ्गता सदा नास्ति किमुत आवरणच्युतिः। वैधर्म्ये, पदार्थानां वैधर्म्ये अणुमात्रेऽपि जायमाने असङ्गता न भवति। तेषां सर्वत्र वैधर्म्यं वर्तते। सर्वत्र वैधर्म्ये सति अवश्यम् असङ्गता नैव भवति। नैव भवति चेत् आवरणच्युतिविषये वक्तव्यं नास्ति, नैव भवति इत्येव अभिप्रायः भवति। अलब्धावरणाः सर्वे धर्माः प्रकृतिनिर्मलाः
आदौ आदौ बद्धाः आदौ बुद्धास्तथा मुक्ताः बुध्यन्ते इति नायकाः। किमस्ति तेषाम् आवरणच्युतिर्नास्ति इति ब्रुवताम् स्वसिद्धान्ते अभ्युपगतं तर्हि धर्माणाम् आवरणं नेत्युच्यते। भवतु इतरेषाम् आवरणच्युतिर्नास्ति इत्युक्तं खलु अज्ञानिनाम् इतरेषां तान्त्रिकाणाम् आवरणच्युतिर्नास्ति इत्युक्तं। तर्हि आवरणच्युतिर्नास्ति चेत् आवरणमस्ति नाम आवरणं सत्यम् इत्यङ्गीकृतं भवति चेत् तथा नास्ति। वस्तुतः आवरणमपि आत्मनि वस्तुतः नास्ति इति वक्तुम् आरभ्यते। अलब्धावरणाः अलब्धम् अप्राप्तम् आवरणम् अविद्यादि बन्धनं येषान्ते अलब्धावरणाः धर्माः बन्धनरहिताः इत्यर्थः। अलब्धावरणाः तेषाम् आवरणं नास्ति। केषां सर्वे धर्माः अलब्धावरणाः एव। ते प्रकृतिनिर्मलाः स्वभावतः एव निर्मलाः स्वभावशुद्धाः आदौ बुद्धाः तथा मुक्ताः। ते आदावेव नाम इदानीं बुद्धाः इदानीं ज्ञाताः ज्ञानानन्तरं तेषाम् आवरणं नष्टं नाम ज्ञानानन्तरम् आवरणं नष्टम् इति वक्तुं न शक्यते। ते आदौ बुद्धाः नाम अनादिकाले अस्मिन् आदौ कदाचित् बुद्धाः नाम तेषाम् इदानीं बुद्धत्वं नास्ति। अतः बुद्धिः जन्या नास्ति तद्विषये इति कृत्वा मोक्षोऽपि जन्यो न भवति। आदौ बुद्धाः आदौ एव मुक्ताः सर्वे आत्मानः नित्यमुक्ताः सर्वे आत्मानः। यस्मात् नित्यबुद्धशुद्धमुक्तस्वभावाः सर्वे आत्मानः। यद्येवं कथं तर्हि बुध्यन्ते इत्युच्यते। भवतु तर्हि आदावेव बुद्धाश्चेत् इदानीं बुध्यन्ते ज्ञायन्ते इदानीं ज्ञायन्ते इति वर्तमानकालिकप्रयोगः कथं स्यात् इति चेत् तत्र उच्यते नायकाः स्वामिनः समर्थाः बोद्धुं बोधशक्तिमत् स्वभावाः इत्यर्थः। नाम बोद्धुं सामर्थ्यं येषां वर्तते तत् सामर्थ्यं दृष्ट्वा इदानीं ज्ञायन्ते इति व्यवहारमात्रं क्रियते। वस्तुतः ते आदावेव बुद्धाः एतेषां सामर्थ्यम् इदानीम् आगतम् इति। यथा नित्यप्रकाशस्वरूपोऽपि सविता प्रकाशते इत्युच्यते यथा वा नित्यनिवृत्तगतयोऽपि नित्यमेव शैलाः तिष्ठन्ति इत्युच्यन्ते तद्वत् इदानीं प्रकाशते इत्युक्तौ किमस्ति वर्तमानकालप्रयोगे इदानीं प्रकाशते इति आगच्छति सविता। तर्हि पूर्वं सवितुः प्रकाशो नास्ति वा सविता नित्यं प्रकाशते तथापि वर्तमानकालप्रयोगः कुतः इत्युक्तौ इदानीं तत् चलति खलु इदानीमपि चलति अतः प्रकाशते इति। एवम् आदौ बुद्धत्वेपि आत्मनः इदानीं बुद्धत्वव्यवहारः इदानीमपि बुध्यमानमेव वर्तते इदानीं प्रकाशमानं वर्तते इदानीमपि पूर्वमपि प्रकाशितं पूर्वमपि प्रकाशः आसीत् इदानीमपि प्रकाश्यते इति तथा उच्यते। इदानीं बुध्यते इति भवतु। अनन्तरं अलब्धावरणाः इत्युक्तं खलु आवरणं पूर्वमेव निवृत्तं तर्हि इदानीं निवर्तते नाम निवर्तते इति वर्तमानकालप्रयोगः कुतः इत्युक्तौ यथा शैलाः इत्युक्तौ पर्वतानां गतिः नित्यनिवृत्तः नाम तेषां गतिरेव अप्रसिद्धा तथापि शैलास्तिष्ठन्ति इत्युच्यते। शैलास्तिष्ठन्ति नाम तेषां गतिप्रतिबन्धः इत्येव खलु। तिष्ठ धातोः अर्थः कः गतिनिवृत्तिः। तेषां गतिनिवृत्तिः नाम तेषां गतिरेव न प्रसिद्धा चेत् गतिनिवृत्तिः कुतः वक्तव्या इत्युक्तौ न गच्छन्ति इति कृत्वा तेषां स्थितिः दृश्यते। तद्वदेव प्रकृतेऽपि अलब्धावरणाश्चेदपि आत्मानः निवर्तते इत्युच्यते। नाम किमपि नास्ति वस्तुतः अलब्धावरणाः अविद्यावशात् आवृतमिव जातम् इदानीं तदपि आवरणं निवर्तते। एवम् आदावेव ज्ञाताः मध्ये अज्ञातत्वमिव जातं तदपि इदानीं निवर्तते नाम ज्ञातमिव भवति इति।
भवतु अग्रे गच्छामः। क्रमतेन हि बुद्धस्य ज्ञानं धर्मेषु तापिनः सर्वे धर्मास्तथा ज्ञानं नेतद्बुद्धेन भाषितं नैतद्बुद्धेन भाषितं। भवतु अत्र अलातशान्तिप्रकरणे अन्तिमः अयं श्लोकः। अन्तिमं तु नमस्कारेण ग्रन्थसमाप्तिं कुर्वन्ति। अतः अलातशान्तिप्रकरणे नाम वस्तुप्रतिपादनविषये अत्र अन्तिमः श्लोकः। भवतु अन्ततो गत्वा अस्माभिः वेदान्तिभिः किमुक्तं? बाह्यार्थो नास्ति इत्येव खलु। बाह्यार्थो नास्ति इति अस्माभिः यदि कथितं तर्हि इदं सर्वं बुद्धसमानं जातं। बौद्धाः यथा बाह्यार्थो नास्ति इति वदन्ति तद्वदेव अस्माभिरपि उक्तम्। अतः द्वैतिनः वदन्ति खलु द्वैतोक्त बौद्धोक्त छर्दि मात्रं, छर्दिः इत्युक्तौ वामिटिङ्ग् नाम बौद्धानां वामिटिङ्ग् सदृशमिदम् इति दूषयन्ति ते न जानन्ति अत्र वैलक्षण्यं किमस्ति इति। बहूनाम् एवं भ्रमः वर्तते। वेदान्तिनां बौद्धसाम्यं सर्वे भ्रमेण तथा सर्वेषां भाति बौद्धसाम्यं वर्तते इति, किन्तु बौद्धसाम्यं नास्ति। बाह्यार्थनिराकरणविषये एव बौद्धसाम्यं, सिद्धान्ते तु बौद्धसाम्यं किमपि नास्ति। तत्र पश्यताम् तद्विषये इदानीं किञ्चित् उच्यते। यस्मात् न हि क्रमते बुद्धस्य तत्र किमस्ति क्रमते न हि बुद्धस्य ज्ञानं धर्मेषु तापिनः। प्रथमतः बाह्यार्थनिराकरणम् अत्र एवं कुर्वन्ति एकेन वाक्येन। बुद्धस्य नाम गौतमबुद्धः इति नास्ति, ज्ञानिनः इति। बुद्धस्य परमार्थदर्शिनः ज्ञानं धर्मेषु न क्रमते। धर्मेषु बाह्यविषयेषु, अत्र धर्मशब्दस्य बाह्यविषयाः अर्थः। बाह्यविषयेषु बुद्धस्य परमार्थदर्शिनः ज्ञानं न क्रमते, न गच्छति। तत्र तापिनः इत्युक्तं। तापिनः इत्युक्तौ तापः अस्ति इति तापि नाम ज्ञानतापः इत्यादिकं वर्तते। तत्र तापिनः तपः अस्ति इति तापि निरन्तरसन्तापवतः आकाशकल्पस्य पूजावतः प्रज्ञावतः इत्यर्थः तापिनः इत्यस्य। नाम तपः अस्य वर्तते इति। नाम तापः नाम औष्ण्यं खलु, ज्ञानकृतम् औष्ण्यं तपः कृतम् औष्ण्यम् अस्य वर्तते इति कृत्वा अयं तापी इत्युच्यते। तस्य पूजावतः तापिनः प्रज्ञावतः सर्वे धर्माः आत्मानः तथा ज्ञानवदेव आकाशकल्पत्वात् न क्रमन्ते क्वचिदपि अर्थान्तरे इत्यर्थः। सर्वे धर्मास्तथा इत्युक्तं खलु। नाम यथा ज्ञानं बाह्यार्थेषु न क्रमते तद्वत् आत्मानः अपि बाह्यार्थेषु न क्रमन्ते। नाम तेषां विषयसंसर्गो न भवति। ज्ञानस्य यथा नास्ति विषयसंसर्गः तथा आत्मनामपि विषयसंसर्गो नास्ति। वस्तुतः अत्र भेदो नास्ति, लोकप्रसिद्धं भेदमादाय आत्मज्ञानयोः एवं प्रतिपाद्यते इति ज्ञातव्यम्। क्वचिदपि अर्थान्तरे यत् यदादौ उपन्यस्तं ज्ञानेन आकाशकल्पेन इत्यादि तदिदम् आकाशकल्पस्य तापिनः बुद्धस्य तदनन्यत्वात् आकाशकल्पं ज्ञानं न क्रमते क्वचिदपि अर्थान्तरे। प्रारम्भे ज्ञानेन आकाशकल्पेन इति प्रार्थनाश्लोके उक्तं, तदत्र आनीयते। आकाशकल्पं ज्ञानं ज्ञेयाश्च स्वाभिन्नाः। नाम अयं यः परमात्मा वर्तते तदभिन्नं ज्ञानं तदभिन्नाश्च धर्माः तदेव अत्र अनुगृह्यते। नाम सर्वमपि परमात्मा भिन्नं ज्ञानं आत्मानो वा सर्वमपि तदभिन्नाः एव, सर्वेपि तदभिन्नाः इति। नाम एकमेव परमार्थतत्त्वं वर्तते। तथा धर्माः आकाशमिव अचलम् अविक्रियं निरवयवं नित्यम् अद्वितीयम् असङ्गम् अदृश्यम् अग्राह्यं
अशनायाद्यतीतं ब्रह्म आत्मतत्त्वं सर्वे धर्माः अपि एतादृशाः एव आत्मभेदः तत्र कोऽपि नास्ति न हि द्रष्टुर्दृष्टेर्विपरिलोपो विद्यते द्रष्टुः दृष्टेः विपरिलोपः अन्यथा भावो वा लोपो वा विनाशो वा नास्ति नाम अत्र मिलित्वा अत्र वदन्ति तत्र जागरूकतया द्रष्टव्यम् नाम ज्ञानी आदाय ज्ञानी वर्तते खलु ज्ञानिनः ज्ञानं पृथक् न भवति विषयान्तरे न संसृज्यते इति प्रथमतः उक्तं तदनन्तरं धर्माः आत्मानः इतरे जीवात्मानः अपि स्वाभिन्नाः न भवन्ति तेऽपि शुद्धाः आकाशवत् तेऽपि ब्रह्मस्वरूपाः नाम सर्वम् एकं ब्रह्मस्वरूपमेव तत्र अयं ज्ञानी इतरे अज्ञानिनः एवं ज्ञानं भिन्नम् इति भेदः कोऽपि नास्ति ज्ञानी ज्ञानम् इतरे आत्मानः सर्वेपि एकमेव इति अत्र अभिप्रायः ज्ञान ज्ञेय ज्ञातृ भेदरहितं परमार्थतत्त्वम् अद्वयम् एतन्न बुद्धेन भाषितम् अतः अत्र सर्वं सम्पिण्डीकृत्य वदन्ति इदम् अस्माकं सिद्धान्तः अयम् अस्माकं सिद्धान्तः किमिति ज्ञानं ज्ञेयं ज्ञाता एतत् त्रयमपि न भिन्नम् अपि तु एकमेव आदिमश्लोके प्रथमश्लोके अयमेव विषयः उक्तः स एव विषयः अत्र अन्तिमश्लोके पुनः उच्यते अनेन प्रकरणार्थः कः इति ज्ञायते नाम एतत् त्रिपुटी निराकृत्य ज्ञाता ज्ञानं ज्ञेयम् इति त्रिपुटीं निराकृत्य सर्वम् एकम् इति द्रष्टव्यम् आत्मैक्यदर्शनं कर्तव्यं तदेव परमार्थतत्त्वम् इदञ्च परमार्थतत्त्वं बुद्धेन न भाषितं बुद्धेन बाह्यार्थनिराकरणं कृतं किन्तु आत्मतत्त्वविषये बुद्धेन नाम गौतमबुद्धेन अथवा तेषाम् अनुयायिनः ये सन्ति तैः न भाषितम् अस्मिन् विषये एवं रीत्या सिद्धान्तः न प्रतिपादितः अतः महान् व्यत्यासः वर्तते बौद्धापेक्षया अस्माकम् इति तदेव पश्यतु इदं न एतन्न बुद्धेन भाषितम् यद्यपि बाह्यार्थनिराकरणं ज्ञानमात्रकल्पना च अद्वयवस्तु सामीप्यम् उक्तम् इदं तु परमार्थतत्त्वम् अद्वैतं वेदान्तेष्वेव विज्ञेयम् अन्यत्र कुत्रापि न ज्ञायते बाह्यार्थनिराकरणं भवतु विज्ञानकल्पनम् इत्यादिकं भवतु किन्तु परमार्थतत्त्वम् अद्वैतं तु वेदान्तेष्वेव ज्ञेयम् अन्यत्र कुत्रापि नोच्यते अतः तत्साम्यं न प्रतिपादनीयम् भवतु अन्तिमः श्लोकः दुर्दर्शम् अतिगम्भीरम् अजं सत्यं विशारदं बुद्ध्वा पदम् अनानात्वं नमस्कुर्मो यथा बलम् शास्त्रसमाप्तौ परमार्थतत्त्वस्तुत्यर्थं नमस्कारः उच्यते प्रथमतः दुर्दर्शम् दुःखेन दर्शनमस्य इति दुर्दर्शम् सर्वैः ज्ञातुं न शक्यते इति अस्ति नास्ति इति चतुष्कोटिवर्जितत्वात् दुर्विज्ञेयं तत्र ज्ञातुं केऽपि धर्माः न सन्ति यः कोऽपि धर्मः वर्तते चेत् धर्मविशिष्टतया ज्ञातुं शक्यते तथा अत्र कर्तुं न शक्यते अत एव अतिगम्भीरं दुष्प्रवेशः महासमुद्रवत् अकृतप्रज्ञैः येषां ज्ञानं नास्ति ते समुद्रे गन्तुं न गच्छन्ति खलु तद्वदेव अज्ञानिनाम् अत्र ब्रह्मणि प्रवेशः कर्तुं न शक्यते अतः दुष्प्रापत्वादेव अतिगम्भीरम् इत्युच्यते समुद्रवत् अजं साम्यं विशारदम् अजः न जायते त्यजः साम्यं समः एकः विशारदं शुद्धम् इति ईदृक्पदम् अनानात्वं नानात्ववर्जितं बुद्ध्वा अवगम्य तद्भूताः सन्तः नमस्कुर्मः एतादृशं तत्त्वं कथं ज्ञातव्यम् अनानात्वपूर्वकं ज्ञातव्यं नानात्वं वर्जयित्वा ऐक्येन द्रष्टव्यं तथा दृष्ट्वा बुद्ध्वा पदम् अनानात्वं दृष्ट्वा नमस्कुर्मः यथा बलं नमस्कुर्मः भवतु अत्र यथा बलं यथाशक्ति इति कुतः उक्तम् इत्युक्तौ अव्यवहार्यमपि व्यवहारगोचरम् आपाद्य यथा बलं यथाशक्ति नमस्कारः कर्तव्यश्चेत्
व्यवहार्यं भवेत् ब्रह्म, किन्तु अव्यवहार्यम्, अव्यवहार्यस्यापि ब्रह्मणः कथञ्चित् व्यावहारिकदृष्ट्या व्यवहार्यतां सम्पाद्य तदनन्तरं नमस्कारः क्रियते इति। यथाशक्ति नमस्कारं कुर्मः, एतादृशं तत्त्वम् इत्युक्त्वा अत्र कारिका समाप्तिर्भवति इति श्रीगौडपादाचार्यकृता माण्डूक्योपनिषत् कारिकाः सम्पूर्णाः। समाप्तम् एतावता। भवतु अत्र स्थापयामः।